अथ 35 सर्गः। ताम् तु रामकथाम् श्रुत्वा वैदेही वानरर्षभात् उवाच वचनम् सान्त्वमिदम् मधुरया गिरा। क्व ते रामेण संसर्गः कथम् जानासि लक्ष्मणम्। वानराणाम् नराणाम् च कथमासीत् समागमः। यानि रामस्य चिह्नानि लक्ष्मणस्य च वानरा तानि भूयः समाचक्ष्व न माम् शोकः समाविशेत्। कीदृशम् तस्य संस्थानम् रूपम् तस्य च कीदृशम् कथमूरू कथम् बाहू लक्ष्मणस्य च शंसमे। एवमुक्तस्तु वैदेह्या हनूमान् मारुतात्मजः ततो रामम् यथा तत्त्वमाख्यातुमुपचक्रमे। जानन्ती बत दिष्ट्या माम् वैदेहि परिपृच्छसि भर्तुः कमलपत्राक्षि संस्थानम् लक्ष्मणस्य च। यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षि वदतः शृणुतानि मे। रामः कमलपत्राक्षः पूर्णचन्द्रनिभाननः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। तेजसादित्यसङ्काशः क्षमया पृथिवी समः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः। रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः। रामो भामिनि लोकस्य चातुर्वर्ण्यस्य रक्षिता मर्यादानाम् च लोकस्य कर्ता कारयिता च सः। अर्चिष्मानर्चितोऽत्यर्थम् ब्रह्मचर्यव्रते स्थितः साधूनामुपकारज्ञः प्रचारज्ञश्च कर्मणाम् राजनीत्याम् विनीतश्च ब्राह्मणानामुपासकः। ज्ञानवान् शीलसम्पन्नो विनीतश्च परन्तपः यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः। धनुर्वेदे च वेदाङ्गेषु च निष्ठितः। विपुलांसो महाबाहुः कम्बुग्रीवः शुभाननः गूढजत्रुः सुताम्राक्षो रामो नाम जनैः श्रुतः। दुन्दुभिः स्वननिर्घोषः स्निग्धवर्णः प्रतापवान् समश्च सुविभक्ताङ्गो वर्णम् श्यामम् समाश्रितः। त्रिस्थिरस्त्रिप्रलम्बश्च त्रिसमस्त्रिषु त्रिताम्रस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यशः। त्रिवलीमांस्त्र्यवनतश्चतुर्व्यङ्गस्त्रिशीर्षवान् चतुष्कलश्चतुर्लेखश्चतुष्किष्कुश्चतुःसमः चतुर्दश समद्वन्द्वश्चतुर्दंष्ट्रश्चतुर्गतिः महोष्ठहनुनासश्च पञ्चस्निग्धोष्टवंशवान् दशपद्मो दशबृहत्त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुस्त्रिभिर्व्याप्नोति राघवः। सत्यधर्मरतः श्रीमान् सङ्ग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियम् वदः। भ्राता चास्य च वैमात्रः सौमित्रिरमितप्रभः अनुरागेण रूपेण गुणैश्चापि तथाविधः। स सुवर्णच्छविः श्रीमान् रामः श्यामो महायशाः ताबुभौ नरशार्दूलौ त्वद्दर्शनकृतोत्सवौ विचिन्वन्तौ महीम् कृत्स्नामस्माभिः सह सङ्गतौ त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धराम् ददर्शतुर्मृगपतिम् पूर्वजेनावरोपितम्। ऋष्यमूकस्य मूले तु बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनम् सुग्रीवम् प्रियदर्शनम्। वयम् च हरिराजन्तम् सुग्रीवम् सत्यसङ्गरम् परिचर्यामहे राज्यात् पूर्वजेनावरोपितम्। ततस्तौ चीरवसनौ धनुः प्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यम् देशमुपागतौ। सतौ दृष्ट्वा नरव्याघ्रौ धन्विनौ वानरर्षभः अभिप्लुतो गिरेस्तस्य शिखरम् भयमोहितः। ततः स शिखरे तस्मिन् वानरेन्द्रोऽव्यवस्थितः तयोः समीपम् मामेव प्रेषयामास सत्वरम्।
तावहम् पुरुषव्याघ्रौ सुग्रीववचनात् प्रभू रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वार्थौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य तम् देशम् प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसम्भाषाद्भृशम् प्रीतिरजायत तत्र तौ कीर्तिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तम् ततः सान्त्वयामास सुग्रीवम् लक्ष्मणाग्रजः स्त्रीहेतोर्वालिना भ्रात्रा निरस्तम् पुरुतेजसा ततस्त्वन्नाशजम् शोकम् रामस्याक्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् सश्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितम् वचः तदासीन्निष्प्रभोत्यर्थम् ग्रहग्रस्त इवांशुमान् ततस्त्वद्गात्रशोभीनि रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूथपाः सम्भ्रष्टा दर्शयामासुर्गतिम् तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवन्त्यवकीर्णानि तस्मिन् विहतचेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधम् तदा तेन देवप्रकाशेन देवेन परिदेवितम् पश्यतस्तानि रुदतस्ताम् यतश्च पुनः पुनः प्रादीपयद्दाशरथेस्तदा शोकहुताशनम् शायितम् च चिरम् तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः कृच्छ्रादुत्थापितः पुनः तानि दृष्ट्वा महार्हाणि दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवे सन्न्यवेशयत् स तवा दर्शनादार्ये राघवः परितप्यते महता ज्वलता नित्यमग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवम् तापयन्ति महात्मानमज्ञगारमिवाग्नयः तवा दर्शनशोकेन राघवः परिचाल्यते महता भूमिकम्पेन महानिव शिरोच्चयः काननानि सुरम्याणि नदीप्रस्रवणानि च चरन्नरतिमाप्नोति त्वामपश्यन् नृपात्मजे स त्वाम् मनुजशार्दूलः क्षिप्रम् प्राप्स्यति राघवः समित्रबान्धवम् हत्वा रावणम् जनकात्मजे सहितौ रामसुग्रीवा बुभाव कुरुताम् तदा समयम् वालिनम् हन्तुम् तव चान्वेषणम् प्रति ततस्ताभ्याम् कुमाराभ्याम् वीराभ्याम् स हरीश्वरः किष्किन्धाम् समुपागम्य वाली युद्धे निपातितः ततो निहत्य तरसा रामो वालिनमाहवे सर्वर्क्षहरिसङ्घानाम् सुग्रीवमकरोत्पतिम् रामसुग्रीवयोरैक्यम् देव्येवम् समजायत हनूमन्तम् च माम् विद्धि तयोर्दूतमुपागतम् स्वम् राज्यम् प्राप्य सुग्रीवः स्वानानीय महाकपीन् त्वदर्थम् प्रेषयामास दिशो दश महाबलान् आदिष्टा वानरेन्द्रेण सुग्रीवेण महौजसः अद्रिराजप्रतीकाशाः सर्वतः प्रस्थिता महीम् ततस्ते मार्गमाणा वै सुग्रीववचनातुराः चरन्ति वसुधाम् कृत्स्नाम् वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलस्त्रिभागबलसंवृतः तेषाम् नो विप्रनष्टानाम् विन्ध्ये पर्वतसत्तमे भृशम् शोकपरीतानामहोरात्रगणागताः ते वयम् कार्यनैराश्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणाम् त्यक्तुमुपस्थिताः विचित्य गिरिदुर्गाणि नदीप्रस्रवणानि च अनासाद्यपदम् देव्याः प्राणाम् त्यक्तुम् व्यवस्थिताः ततस्तस्य गिरेर्मूर्ध्नि वयम् प्रायमुपास्महे
दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् वृषम् शोकार्णवे मग्नः पर्यदेवयदङ्गदः तव नाशम् च वैदेहि वालिनश्च तथा वधम् प्रायोपवेशमस्माकम् मरणम् च जटायुषः तेषाम् न स्वामि सन्देशान् निराशानाम् मुमूर्षताम् कार्यहेतोरिहायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधम् कोपादिदम् वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वच निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो कथयत्तस्य जनस्थाने महद्वधम् रक्षसा भीमरूपेण त्वामुद्दिश्य यथार्थतः जटायोस्तु वधम् श्रुत्वा दुःखितः सोऽरुणात्मजः त्वामाहसवरारोहे वसन्तीम् रावणालये तस्य तद्वचनम् श्रुत्वा सम्पातेः प्रीतिवर्धनम् अङ्गदप्रमुखाः सर्वे ततः प्रस्थापिता वयम् विन्ध्यादुत्थाय सम्प्राप्ताः सागरस्यान्तमुत्तमम् त्वद्दर्शने कृतोत्साहा हृष्टाः पुष्टाः प्लवङ्गमाः अङ्गदप्रमुखाः सर्वे वेलोपान्तमुपागताः चिन्ताम् जग्मुः पुनर्भीमाम् त्वद्दर्शनसमुत्सुकाः अथाहम् हरिसैन्यस्य सागरम् दृश्यसीदतः व्यवधूय भयम् तीव्रम् योजनानाम् शतम् प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वम् च शोकनिपीडिता एतत्ते सर्वमाख्यातम् यथा वृत्तमनिन्दिते अभिभाषस्व माम् देवि दूतो दाशरथेरहम् तन्माम् रामकृतोद्योगम् त्वन्निमित्तमिहागतम् सुग्रीवसचिवम् देवि बुद्ध्यस्व पवनात्मजम् कुशली तव काकुत्स्थः सर्वशस्त्रभृताम्बरः गुरोराराधने युक्तो लक्ष्मणः शुभलक्षणः तस्य वीर्यवतो देवि भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयमसहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविचयैषिणा दिष्ट्याहम् हरिसैन्यानाम् त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापम् तवाधिगमशासनात् दिष्ट्या हि न मम व्यर्थम् सागरस्येह लङ्घनम् प्राप्स्याम्यहमिदम् देवि त्वद्दर्शनकृतम् यशः राघवश्च महावीर्यः क्षिप्रम् त्वामभिपत्स्यते सपुत्रबान्धवम् हत्वा रावणम् राक्षसाधिपम् माल्यवान्नाम वैदेहि गिरीणामुत्तमो गिरिः ततो गच्छति गोकर्णम् पर्वतम् केसरीहरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थे नदीपतेः पुण्ये शम्बसादनमुद्धरन् यस्याहम् हरिणः क्षेत्रे जातो वातेन मैथिली हनूमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थम् तु वैदेहि भर्तुरुक्ता मया गुणाः अचिरात् त्वामितो देवि राघवो नयिता ध्रुवम् एवम् विश्वासिता सीता हेतुभिः शोककर्षिता उपपन्नैरभिज्ञानैर्दूतम् तमधिगच्छति अतुलम् जगता हर्षम् प्रहर्षेण तु जानकी नेत्राभ्याम् वक्रपक्ष्माभ्याम् मुमोचानन्दजम् जलम् चारु तद्वदनम् तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट् हनूमन्तम् कपिम् व्यक्तम् मन्यते नान्यथेति सा अथोवाच हनूमांस्तामुत्तरम् प्रियदर्शना एतत्ते सर्वमाख्यातम् समाश्वसि हि मैथिली किम् करोमि कथम् वा ते रोचते प्रतियाम्यहम् हते सुरे संयति शम्बसादने कपिप्रवीरेण महर्षि चोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 35 सर्गः।